अस्तु प्रथमं प्रार्थना श्लोकान् वदामः. ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा. गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म स्वागतम् सहना भवतु खलु. सहना भवतु इति अन्यः प्रार्थना श्लोकः अस्ति. तं श्लोकमपि कदापि वदामः. अस्तु. अन्ये ध्वनि श्रूयते. आमाम्, अनिष्टः ध्वनिः अपि श्रूयते. कृपया सर्वे म्यूट् मध्ये भवन्तु. यदा वक्तुम् इच्छन्ति तदा ध्वनिमुखात् बहिर्गच्छन्तु. अद्य अस्तु अद्य वयं पाठेषु प्रविशामः. तस्मात् पूर्वम् अहम् एकं प्रष्टुम् इच्छामि. अत्र ये ये सन्ति ते सर्वे वाट्साप् ग्रूप् निमन्त्रण ई पत्रं प्राप्तवन्तः वा? The invitation email for the WhatsApp group. अत्र कोऽपि अस्ति वा यः न प्राप्तवान् अथवा प्राप्तवती? अहं प्राप्तवती. मम नाम उमा मीनाक्षी. परन्तु यदा क्लिक् कृतवती तदा किमपि न अभवत्, अतः अहं न जानामि किमपि अग्रे गतं वा न. तदेव समस्या गूगल् ग्रूप् मध्ये न जानामि किम् अभवत्. भवती फोन् मध्ये कृतवती वा कम्प्यूटर् मध्ये कृतवती वा? कम्प्यूटर् मध्ये.